Chapter 4, Sloka 3. स एवायं मया तेद्य, स एवायं मया तेद्य, स एवायं मया तेद्य, योगः प्रोक्तः पुरातनः, योगः प्रोक्तः पुरातनः, योगः प्रोक्तः पुरातनः। स एवायं मया तेद्य, योगः प्रोक्तः पुरातनः, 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 स एवायं मया तेद्य, योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति, भक्तोऽसि मे सखा चेति, भक्तोऽसि मे सखा चेति, रहस्यं ये तदुत्तमम्, रहस्यं ये तदुत्तमम्, रहस्यं ये तदुत्तमम्। भक्तोऽसि मे सखा चेति, रहस्यं ये तदुत्तमम्, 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 भक्तोऽसि मे सखा चेति, रहस्यं ये तदुत्तमम्। स एवायं मया तेद्य, योगः प्रोक्तः पुरातनः, भक्तोऽसि मे सखा चेति, रहस्यं ये तदुत्तमम्। Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.